आधारं सर्वविद्यानां हयग्रीवमुपास्महे अनानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे. स्वामी 560வது ஸ்லோகம். என்ன? ज्ञानाब्धि रक्षण शरणः कणभक्षकश्च श्रीपक्षिलोप्युदयनः स च वर्धमानः गंगेश्वरो शशधरो बहवश्च नव्याः ग्रन्थैर्निरुन्धत इमे हृदयान्धकारम्. श्लोकस्य अर्थः कः इत्युक्ते अब्धिः नाम समुद्रम्, ज्ञानाब्धिः नाम ज्ञानसमुद्रं कः, अक्षचरणः इत्युक्ते पाद नाम कणादमहर्षिः, अनन्तरं कः इत्युक्ते कणभक्षकः, कणादमुनिः, सकल सप्तपदार्थ तत्त्व वेत्ता, अनन्तरं श्रीपक्षिलः, श्रीपक्षिलः इति न्यायशास्त्रस्य रचना प्रणेता अस्ति. अनन्तरं उदयनः, उदयनाचार्यः इति एकः, स च वर्धमानः, एवं वर्धमानः इति. अनन्तरं गङ्गेश्वरः, गङ्गेशोपाध्यायः इति तत्त्वचिन्तामणि इति ग्रन्थस्य. अनन्तरं शशधरः, शशधरः इत्युक्ते कश्चन. इदानीं दासेन किञ्चित् वक्तव्यमस्ति. किम् इत्युक्ते न्यायशास्त्रस्य प्रथा, न्यायशास्त्रस्य महिमा वक्तव्यम्. किम् इत्युक्ते न्यायशास्त्रं नाम किम् इत्युक्ते तर्कशास्त्रं, वाक्यशास्त्रं, प्रमाणशास्त्रम् इति नामान्तरम् अस्ति. न्यायशास्त्रस्य प्रणेता कः इत्युक्ते गौतममहर्षि. गौतममहर्षि न्यायसूत्राणि रचयामास. न्यायसूत्राणि कति वर्तन्ते? 38,500 सूत्राणि वर्तन्ते. तादृश न्यायसूत्रस्य व्याख्यानं कृतं वात्स्यायनः इति महर्षिणा. तदा अनेन न्यायभाष्यम् इति नाम कृतं. तस्य नामान्तरमस्ति वात्स्यायनमहर्षिणा कृतम् इति कारणात् वात्स्यायनभाष्यम् इत्यपि नाम वर्तते. अनन्तरं न्यायभाष्यम् अस्ति, न्यायभाष्यस्य वार्तिकम् इति एकम् अस्ति. अनन्तरं न्यायभाष्यवार्तिकटीका इति एतावत् पर्यन्तम् अस्ति. अनन्तरम् उदयनाचार्यः इति एते आचार्याः. तत्र एते नैयायिकाः आस्तिकदर्शनवादिनः, आस्तिकदर्शनवादिनः इति वदन्ति. आस्तिकदर्शनं नाम अस्ति ईश्वरः इति ये अङ्गीकुर्वन्ति ते आस्तिकाः. एते नैयायिकाः ईश्वरम् अनुमानेन अङ्गीकुर्वन्ति, अनुमानेन अङ्गीकुर्वन्ति, अतः एते आस्तिकाः भवन्ति. तत्र उदयनाचार्यः न्यायकुसुमाञ्जलिः इति एकस्मिन् ग्रन्थे तत्र अनुमानेन ईश्वरं निरूपयन्ति. अतः अनन्तरम् उदयनाचार्यग्रन्थः आत्मतत्त्वविवेकः, आत्मा जीवात्मा नाम कः, परमात्मा नाम कः इति विचारं करोति. एवं द्रव्यकरणावलिः इति. इदानीं प्रश्नः भवति, एते ग्रन्थाः कीदृशग्रन्थाः इत्युक्ते प्राचीनन्यायग्रन्थाः इति उच्यते. तर्हि कमलवल्ली मेडं प्रश्नं कुर्वन्ति, प्राचीनन्यायग्रन्थो नाम कः इत्युक्ते सामान्यरूपेण संस्कृतभाषायां येषां ज्ञानं भवति, संस्कृते सामान्यं यद् काव्यादिज्ञानं भवति तैः अपि अध्ययनं कर्तुं शक्यते, तादृशमस्ति प्राचीनन्यायपरम्परा. अनन्तरमेव नवीनतर्कपरम्परा इति काचन परम्परा आरब्धा अस्ति, गङ्गेश उपाध्यायः इति. तैः विरचितः एव तत्त्वचिन्तामणिः इति ग्रन्थः. तत्त्वचिन्तामणिः इति ग्रन्थः. तत्त्वचिन्तामणिग्रन्थस्य अनन्तरं तत्त्वचिन्तामणिग्रन्थस्य व्याख्यानं कश्चन कृतवान्. तस्य नाम अस्ति रघुनाथशिरोमणिः इति. सः किं कृतवान्? दीधितिः इति नाम कृतवान्. ग्रन्थस्य नाम किं कृतवान्? दीधितिः.
दीप्तिः इति ग्रन्थस्य व्याख्यानं तावत् त्रयः कृतवन्तः। मधुरानाथतर्कवागीशः इति कश्चन, जगदीशतर्कालङ्कारः इति कश्चन, गदाधरभट्टाचार्यः इति। एते सर्वे वेस्ट् बेङ्गाल् इति इदानीं यदुच्यते तत्र नवद्वीपम् इति कश्चन वर्तते, तत्र प्रदेशे आसन् इति श्रूयते। अत्र जगदीशतर्कालङ्कारः तावत् जागदीशी इति उच्यते, गदाधरभट्टाचार्याणां गादाधरी इत्युच्यते, मधुरानाथस्य माधुरी इत्युच्यते। एकक्षणम् आगमिष्यामि। हलो, क्षम्यता। अत्र न्यायशास्त्रस्य प्रणेता तत्त्वचिन्तामणि रघुनाथशिरोमणि, अनन्तरं गदाधरः। अत्र मधुरानाथः इति तर्कवागीशः इति ते तावत् अनुमानं प्रमाणं प्रधानतया ते कृतवन्तः। जगदीशतर्कालङ्कारः तावत् शब्दशक्तिप्रकाशिका इति शब्दप्रमाणं, परन्तु गदाधरभट्टाचार्यः एव सर्वेषामपि ग्रन्थानां, नाम प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः इति चतुर्णामपि प्रमाणानां पृथक् पृथक् ग्रन्थान् रचयामास। अतः गादाधरी सर्वत्र भारतदेशे व्याप्तम् अस्ति। नवीनतर्कपर्व अनन्तरं गङ्गे विश्वनाथपञ्चाननभट्टाचार्यः इति, अनन्तरं तर्कसङ्ग्रहः इति, एते नवीनतर्कपरम्परायाः वर्तते। एवमेव तन्मध्ये तत्र न्यायकन्दली इति एकः ग्रन्थः इति, एते ग्रन्थाः न्यायशास्त्रे ग्रन्थाः भवन्ति। अतः एतादृश रघुनाथशिरोमणिः, विश्वनाथः, भवानन्दः, जगदीशः, गदाधरप्रभृतयः शास्त्रप्रबन्धैः हृदयान्धकारं निरुन्धत, हृदये विद्यमानं यद् अज्ञानं निवारितवन्तः इति अस्य श्लोकस्य अर्थः। अवगतो वा मैडम्? शास्त्रस्य परिचयः ज्ञातो वा? किमपि अवगतं वा? अवगतं स्वामि। अत्र पूर्वमेव एक मोघं रुणद्धि विमलीकुरुते च बुद्धिम् इति उक्तम्। इदानीम् अनन्तरं मीमांसकमतवर्णनमस्ति। किं मीमांसकमतम्? अपरत्र व्योमयानमात् ततः निर्वर्ण्य सोपलम् मीमांसकः कदिचिदत्र मिलन्ति वेद सामान्यशासनकृतोऽपि न तेऽभिवन्द्याः उद्घोषितोऽप्युपनिषद्भिरशेषशेषी ब्रह्मैव नाभ्युपगतः पुरुषोत्तमैः पुरुषोत्तमो यः। स्वामिन् अस्मिन् देशे मीमांसकाः जैमिनी महर्षिः मीमांसकमतस्य प्रणेता वर्तते। तस्य तेन किं कृतं? कर्मविचारणा प्रतिपादकशास्त्रविदः उपलभ्यन्ते। कर्मविचारशास्त्रं मिलन्ति। ते वेदस्य प्रामाण्यम् अङ्गीकुर्वन्ति। वेदः स्वतः प्रमाणम् इति वदन्ति। तेन नमस्कारयोग्याः न भवन्ति। पश्यन्तु, वेद प्रामाण्य साधन कृतोपि न ते अभिवन्द्या, ते तावत् वन्दनार्हाः न भवन्ति। कुतः? उपनिषद्भिः। उपनिषत् शिरसि नाम उपनिषत् शिरसि नाम उपनिषत् भागे वेदभागस्य शिरसि यत् ब्रह्म प्रतिपादितम् उद्घोषितं वर्तते, परब्रह्म पुरुषोत्तमः नारायण एव आत्मा वा इदमग्र आसीत् न ब्रह्माणे शानः नारायणः एको आसीत् इति यदुक्तं तत् नाभ्युपगतः, न स्वीकृतं। स्वामी, वेदः अङ्गीकृतः, वेद प्रतिपाद्य परमात्मा नाङ्गीक्रियते चेत् कर्म कारणं नाम जगज्जन्मादिकं प्रति किं कारणम् इत्युक्ते कर्मैव कारणम् इति मीमांसकानां सिद्धान्तः। अतः ते मीमांसकाः नाङ्गीकर्तव्याः इति श्लोकस्य अर्थः। पुनः वदामि,
मीमांसकाः कदिचित् तत्र मिलन्ति वेद प्रामाण्य साधन कृतो विनतेऽभिवन्द्याः उद्घोषितोऽप्युदनिजद्भिरर्धे जजेजी ब्रह्मैव नाभ्युपगतः प्रोक्तमो यैः स्वामिन् सकल प्रपंच विलेपि आत्मा इति परमात्मा यद् अंगीकृतं सर्वैः वेदान्तिभिः तदेतेन अंगीकृतवन्तः इति। अनन्तरं विशिष्य मीमांसकगोष्ठ्यां विशुद्धाः शबरादेः शबरा इत्युक्ते वेडः इति उच्यते। सबरस्वामी मीमांसा सूत्रस्य भाष्यकर्ता भवति सबरस्वामी कुमारिलभट्टः। तदा इति भगवत् भक्तानां विनिन्दिनीयाः भगवत् भक्तैः विनिन्दिताः भवन्ति इति। कथं ज्ञायते इत्युक्ते ते मीमांसात्र लोकप्रसिद्धाः सर्वर्षीणां संहिरेणैव सत्तां चैतन्यापश्यन्नवं देवतानां चक्रुर्विश्वं नश्वरं मन्यमानाः। स्वामी ते मीमांसकाः किं कुर्वन्ति? ते मीमांसा शास्त्रं लोकप्रसिद्धाः। मीमांसा शास्त्रम् इति शास्त्रशब्देन ते प्रसिद्धाः लोकप्रसिद्धाः लोके प्रसिद्धाः। एते किराताः मांसैः मांसभक्षकाः मांसभक्षकैः जनैः सहिताः ते भवन्ति। ते सर्वऋषीणां सर्वव्यास वशिष्ठादि ऋषीणां स्थितिं नैव सेगिरे न अंगीकृतवन्तः न अंगीकुर्वन्ति। कुतः इत्युक्ते चैतन्यस्यापन्नवं देवतानां मीमांसकाः तावत् ईश्वरं नाङ्गीकुर्वन्ति। अतः ते तावत् देवतानामेव अग्नीन्द्रादि देवतानामेव चिद्रूपत्वं लोपं कृतवन्तः। नाम अग्नि इंद्र देव विग्रहो हविरादानम् इति तेषां नानाकर्तृकयागेषु नश्वरं मन्यमानाः एतत् सर्वं नाङ्गीकुर्वन्ति। नाम मीमांसाशास्त्रे संसारस्य नाशवान् संसारस्य नाशकः लोके विद्यमान देवता चैतन्यमपि नास्ति। नाम विग्रहः अविरादानम् इत्यादिकं न तेषां नास्ति। नाम देवतायाः एव फलप्रदत्वं नाम कर्म यागादीनामेव फलप्रदत्वम् इति ते अङ्गीकुर्वन्ति मीमांसकाः इति मीमांसक विषये दूषणं करोति विश्वावसु सखे निखिल निगमनार्थ निर्धारण बद्धादरेषु मीमांसकेषु मास्मसन्नख्येताः। पश्यन्तु वेदानां निर्धारणे निश्चय बद्धादरेषु मीमांसकेषु मास्मसन्नेकताः तेषां दूषणं मास्तु इति। कुतः आदौ धर्मे प्रमाणं विविध विधिविधां शेषतां च प्रयुक्तिं पूर्वापर्याधिकारौ तदनु बहुविधं चातिदेशं यरोहं पाठं तन्त्रं प्रसङ्गं नयन नयन सतैः सम्यक् आलोचयद्भ्यो भिन्ना मीमांसकेभ्यो विदधति भुविके साधरं वेदरक्षां। स्वामी एते तावत् मीमांसकाः वेदरक्षकाः इति वदन्ति। कथम्? आदौ 12 अध्यायगणितं मीमांसाशास्त्रं तत्र धर्मे प्रमीयमाणे तु वेदेन करणात्मना इति कर्तव्यता भागः मीमांसा पूरयिष्यति इति एकं श्लोकं वर्तते, एकं पद्यं वर्तते। तत्र तेषां तावत् 12 अध्यायाः वर्तन्ते प्रमाण भेद शेषत्वम् इत्यादिकम्। अतः प्रथमाध्याये धर्मस्य लक्षणं कथयन्ति। प्रथमं सूत्रं मीमांसकानां सूत्रं किं? चोदना लक्षणो अर्थो धर्मः। चोदना लक्षणोऽर्थो नाम अग्निगोत्रं जुगोति वसन्ते वसन्ते ज्योतिषा चेत इत्यादि वाक्यम्। एवं द्वितीयाध्याये अनेक प्रकाराः विधयः तत्र विविध विविध विधिविधां शेषतां च प्रयुक्तं। द्वितीयाध्याये शेषत्वम् उक्तम्। अनन्तरं तृतीयाध्याये सर्वं प्रत्याध्यायं शेषताम् अंगत्वं प्रमाण भेद शेषत्वं प्रयुक्तिः। प्रयुक्तिः नाम प्रयोज्य प्रयोजक भावः। कः करोति किमर्थं करोति किं प्रयोजनम् इति विषयः।
अनन्तरं प्रमाणभेदशेषत्वप्रयुक्तिक्रमसंज्ञका क्रमः इत्युक्ते कस्य यागस्य करणानन्तरं कस्य यागस्य कर्तव्यः इति विषयः प्रवृत्तिक्रमसंज्ञा अनन्तरम् अधिकारः अधिकारः कस्य वर्तते यागकरणे केषाम् अधिकारः वर्तते एवम् अनेकरूपेण ऊहः तन्त्रम् इत्यादि रूपेण द्वादश पौर्वापर्याधिकारोपकृतं जाति देशं तदोक्तं वादं तन्त्रं प्रसङ्गानेन एवं रूपेण मीमांसकैः द्वादश अध्यायैः यथार्थबोधनं तावत् अङ्गीकृतं ते एव वेदस्य प्रामाण्यं साधितवन्तः अतः तेषां पक्षः अङ्गीकरणीयः इति विश्वावसुः कथयति अवगतो वा मैडम् पुनः स्वः इदं पद्यं वदामि स्वः पुनः इदं वदामि वेदस्य रक्षां प्रतिपादयति यथार्थ निर्णये यदा पश्य तावत् भगवता जीवनेन साधनं वैदिकैः अनतिक्रमणीयमिति अत्र अनन्तरश्लोकः अस्ति श्वः पश्यामः श्वः पश्यामः